ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। धरोवाच भगवन् परमेशान भक्तिरव्यभिचारिणी प्रारब्धं भुज्यमानस्य कथं भवति हे प्रभो। विष्णुरुवाच प्रारब्धं भुज्यमानोऽपि गीताभ्यासरतः सदा समुक्तः स सुखी लोके कर्मणा नोपलिप्यते। महापापादिपापानि गीताध्यानं करोति चेत् क्वचित् स्पर्शं न कुर्वन्ति नलिनीदलम् अम्भसा। गीतायाः पुस्तकं यत्र यत्र पाठो प्रवर्तते तत्र सर्वाणि तीर्थानि प्रयागादीनि तत्र वै। सर्वे देवाश्च ऋषयो योगिनः पन्नगाश्च ये गोपाला गोपिका वापि नारद उद्धव पार्षदैः। सहायो जायते शीघ्रं यत्र गीता प्रवर्तते। यत्र गीता विचारश्च पठनं पाठनं श्रुतं तत्र अहं निश्चितं पृथ्वी निवसामि सदैव हि। गीताश्रयो अहं तिष्ठामि गीता मे च उत्तमं गृहं। गीताज्ञानम् उपाश्रित्य त्रीन् लोकान् पालयामि अहं। गीता मे परमा विद्या ब्रह्मरूपा न संशयः। अर्थमात्रा अक्षरा नित्या स्वनिर्वाच्य पदात्मिका। चिदानन्देन कृष्णेन प्रोक्ता स्वमुखतो अर्जुनं वेदत्रयी परानन्दा तत्त्वार्थज्ञानम् अञ्जसा। यो अष्टादश जपेद् नित्यं नरो निश्चलमानसः ज्ञानसिद्धिं स लभते ततो याति परं पदं। पाठे समर्थो सम्पूर्णे तदर्थं पाठम् आचरेत् तदा गोदानजं पुण्यं लभते न अत्र संशयः। त्रिभागं पठमानस्तु गङ्गास्नानफलं लभेत् षडंशं जपमानस्तु सोमयागफलं लभेत्। एक अध्यायं तु यो नित्यं पठते भक्तिसंयुतः रुद्रलोकम् अवाप्नोति गणो भूत्वा वसेच्चिरम्। अध्यायश्लोकपादं वा नित्यं यो पठते नरः स याति नरतां यावद् मनुकालं वसुन्धरे। गीतायाः श्लोकदशकं सप्तपञ्चचतुष्टयं द्वौ त्रीन् एकं तदर्थं वा श्लोकानां यः पठेन्नरः चन्द्रलोकम् अवाप्नोति वर्षाणाम् अयुतं ध्रुवम्। गीतापाठसमायुक्तः अमृतो मानुषतां व्रजेत्। गीता अभ्यासं पुनः कृत्वा लभते मुक्तिम् उत्तमां। गीता इति उच्चारसंयुक्तो म्रियमाणो गतिं लभेत्। गीतार्थश्रवणासक्तो महापापयुतोऽपि वा वैकुण्ठं समवाप्नोति विष्णुना सह मोदते। गीतार्थं ध्यायते नित्यं कृत्वा कर्माणि भूरिशः जीवन्मुक्तः स विज्ञेयो देहान्ते परमं पदं। गीताम् आश्रित्य बहवो भूभुजो जनकादयः निर्धूतकल्मषालोके गीतायातः परं पदम्। गीतायाः पठनं कृत्वा माहात्म्यं नैव यः पठेत् वृथा पाठो भवेत् तस्य श्रम एव हि उदाहृतः। एतन्माहात्म्यसंयुक्तं गीताभ्यासं करोति यः स तत्फलम् अवाप्नोति दुर्लभां गतिम् आप्नुयात्। सूत उवाच माहात्म्यम् एतद्गीतायाः मया प्रोक्तं सनातनं। गीता अन्ते च पठेद्यस्तु यद् उक्तं तत्फलं लभेत्। इति श्रीवराहपुराणे श्रीगीतामाहात्म्यं सम्पूर्णम्।